पश्यत्तदभवत्तदासीत तदा स्वदिमद्भुतं प्रियमिन्द्रस्य काम्यम् सलिं मेधाभयासि भक्तु स्वाहा काम्ये देवगणाः पितरश्चोपासते तया मामध्यमे दयाग्ने वेदाविनं कुरु स्वाहा मेधां मे वरुणो ददातु मेधाग्निः प्रजापतिः मेधामिन्द्रशपायुष्टवेधान् ददातु मे स्वाहा इदं मे ब्रह्मा नक्षत्रं चोदेश्रियमश्नुतं मयि एवाददतु श्रियमुत्तमान् तस्यै ते स्वाहा कायेन वाचा मनसेन्द्रिये वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि परद्रष्टं मात्राहीनं स्वयं भवेत् सर्वं क्षम्यतां देव नारायण नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम यत्करोमि यदश्नामि यच्चोमि यदामि यत्प्रशस्यामि भगवन् तत्करोमि धर्मणां ब्रह्मार्पणं ब्रह्मवे ब्रह्माग्नो ब्रह्मणाहुत ब्रह्मयोगेन गन्तव्यं ब्रह्मकर्मसमाधिना अन्तहीनं क्रियाहीनं भक्तिहीनं जनार्दन यद्युदन्तु मया एव परिपूर्णं तदस्तु ते चित्तानि शेषाणि तवस्त्रमात्मानि वै ज्ञानि येषां शेषाणां कृष्णानुस्मरणं परं श्रीकृष्ण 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 यज्ञेश्वर